ओम सर्वेभ्यः श्रोतृभ्यः नमः। मुनित्रयं नमस्कृत्य सूक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। गतपाठे अस्माभिः यद्यत् पठितं तदेकवारं स्मरामः। द्वन्द्वसमासप्रकरणे वयं स्मः। अस्मिन् द्वन्द्वसमासप्रकरणे तत्र अपि एकवद्भावव्यवस्था अस्माभिः पठ्यमाना वर्तते। विभाषा वृक्षमृगतृणधान्यव्यञ्जनपशुशुकोन्यश्वबडव पूर्वापराधरोत्तराणाम् इति सूत्रमस्माकं प्रचलति। तत्सूत्रान्तर्गतत्वेन अस्माभिः वार्तिकम् एकं पठितं। फलसेना वनस्पति मृगशकुनि क्षुद्रजन्तुधान्यतृणानां बहुप्रकृतिरेव द्वन्द्वः एकवद्भवति इति वाच्यम्। तत्र कश्चन नियमविशेषः पठितः। तेन बदरामलकानि च बदरामलकम्, बदराणि च आमलकानि च बदरामलकम् इति भवति। यदा एतद्द्वन्द्व गतानि पदानि बहुत्वेन प्रयुज्यमानानि सन्ति तदा। यदा तु एकत्वेन अथवा द्वित्वेन अस्य द्वन्द्वस्य एतेषाम् एतत् शब्दसम्बद्धस्य द्वन्द्वस्य किं शब्दसम्बद्धस्य द्वन्द्वस्य इत्येतत् वार्तिके ये शब्दाः पठिताः सन्ति तच्छब्दसम्बद्धस्य द्वन्द्वस्य। यथा बदरामलके रथिकाश्वारोहौ लक्षण्यग्रोधौ इत्यादयः प्रयोगाः अस्माभिः पठिताः एव। ततः एतावान् विचारः अस्माभिः कृतः। अग्रे तत्र इदानीं विभाषा वृक्षमृगतृणधान्य इत्यादि सूत्रस्य अवशिष्टः विचारः अग्रे अस्ति अस्माभिः कर्तव्यः। तदर्थम् अत्र अग्रे ननु इति कृत्वा कश्चन पक्षः उपस्थाप्यमानः वर्तते व्याख्यात्रा। तं पक्षम् आदौ पश्यामः, शृणुमः, अवगच्छामः, ततः परं सिद्धान्ते प्रवेक्ष्यामः। किं कथयति चेत् ननु चार्थे द्वन्द्वः इत्यनेन इतरेतरयोगसमाहारद्वन्द्वाभ्यामेव एकत्वविकल्पस्य सिद्धत्वात् विभाषा वृक्षमृगतृणधान्य इति सूत्रं व्यर्थम्। एवं खलु? चार्थे द्वन्द्वः इत्यनेन समाहारः अपि क्रियते खलु? समाहारः अपि क्रियते, अपि च इतरेतरयोगद्वन्द्वः अपि क्रियते। तत्र यदा अस्माकं समाहारविवक्षा भवति तदा वयं समाहारद्वन्द्वं कुर्मः। यदा तत्र इतरेतरयोगद्वन्द्वविवक्षा भवति तदा वयम् इतरेतरयोगद्वन्द्वसमासं कुर्मः। क्वचित् नियमाः वर्तन्ते पूर्वम्। नाम समाहारत्वेनैव एकत्वे सिद्धे कुतः द्वन्द्वश्च प्राणिदूरसेनाङ्गानाम् इत्यस्य आरम्भः चेत् समाहारद्वन्द्वः एव तेषां यथा भवतु तथा सः आरम्भः तत्र क्रियते। अपि च अधुनैव अस्माभिः तत्र वार्तिकमपि पठितं। फलसेना इत्यादीनां बहुप्रकृतिकस्य एव द्वन्द्वः यः भवति सः एकवद्भावः भवति। अपि च समाहार इतः प्राक्तन द्वन्द्वश्च प्राणिदूरसेनाङ्गानाम् इत्यतः आरभ्य द्वन्द्वे समाहारे एव एकवद्भावः। समाहारद्वन्द्व एव इति न, समाहारे एव तत्र एकवद्भावः भवति। तत्रापि वार्तिकस्य नियमः अपि अस्माकं बुद्धौ अस्ति। बह्व्यः व्यवस्थाः अत्र अस्माकं सविधे सन्ति। तासु बह्वीषु पठितासु व्यवस्थासु अग्रे अयं विचारः क्रियते। कश्चन पक्षः उच्यमानः वर्तते। चार्थे द्वन्द्वः इत्यनेन तत्र इतरेतरयोगः अपि विधीयते। कः द्वन्द्वः? अपि च
इतरेतरयोगद्वन्द्व समाहारद्वन्द्वाभ्यामेव एकत्वविकल्पस्य एकत्वस्यापि विकल्पः भविष्यति एव खलु। कुतः? एकत्वविकल्पार्थं खलु इदं सूत्रमारब्धं। किं? विभाषा वृक्षमृगतृणधान्यम्। अतः समाहारद्वन्द्वः चार्थे द्वन्द्वः इत्यनेन इतरेतरयोगद्वन्द्वः अपि विधीयते, समाहारद्वन्द्वः अपि विधीयते। अतः समाहारे एव एकत्वं भवति, समाहारद्वन्द्वे एव एकत्वं भवति इति अस्माभिः पूर्वं नियमः प्रतिपादितः वर्तते खलु। अतः समाहारद्वन्द्वपक्षे एकत्वं भविष्यति। केषां? मृगतृणधान्यादीनां, वृक्षमृगतृणादीनां। यत्र समाहारः नास्ति, इतरेतरयोगद्वन्द्वः विवक्ष्यते, तत्र तु एकत्वं न भविष्यति। एवं खलु। यतः समाहारे एव तत्र एकत्वम्, एवं खलु। अतः इदं सूत्रं व्यर्थम्। किं सूत्रं? विभाषा वृक्षमृगतृणधान्ये इति सूत्रं व्यर्थम् इति आशंका क्रियते। अस्याः आशंकायाः निरासः इदानीम् अग्रे क्रियमाणः वर्तते ग्रन्थकारेण। किं कथयति? विभाषेत्यादि विकल्पार्थमित्यन्तम्, अर्थात् तत्र समाधानं मूले विभाषा इत्यतः आरभ्य विकल्पार्थम् एतावत् पर्यन्तं कथयति। किं तत्र उक्तवान्? पश्यन्तु। विभाषा वृक्षमृगतृणधान्ये इति सूत्रे ये अप्राणिनः तेषां ग्रहणं जातिरप्राणिनाम् इति नित्ये प्राप्ते विकल्पार्थम्। नाम ये प्राणिवाचकाः न सन्ति, क्व? विभाषा वृक्षमृगतृणधान्ये इत्यादिषु। समीचीनम्। तेषां ग्रहणं, यथा अप्राणिवाचिनः तत्र के भवितुमर्हन्ति? पश्यन्तु, एकवारं दृष्टिपातं कुर्वन्तु। तृणम् अस्ति, धान्यम् अस्ति, व्यञ्जनम् अस्ति, पूर्वापर इति अस्ति, अधरोत्तर इति अस्ति। केचन वृक्षम् अपि अप्राणित्वेन गृह्णन्ति। वस्तुतः वृक्षः प्राणवान् एव भवति। पश्यामः अत्र कीदृशम् उदाहरणं दास्यते इति खलु। अतः सूत्रस्य वैयर्थ्यं न चिन्तनीयं। तत्र पठिताः ये शब्दाः वर्तन्ते अप्राणिनः, सर्वेषामपि शब्दानां विषये वदिष्यति। नाम सूत्रस्य समग्रतया चारितार्थ्यं वक्ष्यते, तद् ध्यानेन श्रोतव्यम्। नाम ये अप्राणिनः सूत्रे पठिताः तेषां ग्रहणं जातिरप्राणिनाम् इति नित्ये प्राप्ते विकल्पार्थम्। समीचीनम्। यदि एतत् सूत्रं न कुर्मः, अस्मिन् सूत्रे अप्राणिवाचकानः ये सन्ति केचन शब्दाः, तान् शब्दान् यदि न पठामः, तर्हि जातिरप्राणिनाम् इत्यनेन नित्यतया तत्र एकवद्भावः स्यात्। बहुत्वे, बहुवचने अपि नित्यतया एकवद्भावः स्यात्। यदि तेषु फलसेना वनस्पति इत्यादिषु कोऽपि अप्राणिवाचकः अस्ति, तर्हि अपि बहुवचनान्ते सत्यपि नित्यतया तत्र एकवद्भावः स्यात्। परन्तु तत्र नित्यतया एकवद्भावः न, अपि तु नित्यबहुवचनान्ते इति उक्तं मया, तन्न वक्तव्यम्, एवं वक्तव्यम्। पुनः वदामि। नाम बहुवचनान्ताः, नाम बहुप्रकृतकयः एव तत्र समस्यन्ते इति वार्तिकेन सह अपि सम्बन्धः अस्माभिः स्थापनीयः। अतः इदं कथयन् अस्मि। यदि तत्र विभाषा वृक्षमृगतृणधान्ये इत्यत्र वार्तिकोक्तेषु कोऽपि अस्ति, अपि च अप्राणिवाचकः अपि अस्ति, तर्हि तत्र वार्तिकं स्वीकृत्य एव अस्माभिः विचारः कर्तव्यः। सद्यः तु वयं सूत्रस्य चारितार्थ्यविषये, सूत्रस्य प्रयोजनविषये चिन्तयन्तः स्मः। व्याख्याता यद् पूर्वपक्षी यः कथयन्नस्ति, नाम प्रकृते सूत्रं व्यर्थं, तस्य कृते उच्यमानं वर्तते, भोः व्यर्थं नास्ति। अत्र ये अप्राणिनः पठिताः वर्तन्ते, अप्राणिनां यद् ग्रहणं कृतं वर्तते, तद् जातिरप्राणिनाम् इत्यनेन नित्यतया एकवद्भावे प्राप्ते विकल्पार्थम् इदं सूत्रम् आरब्धं वर्तते। अतः विकल्पस्तत्र अपेक्षितः। एतद्विषये कथयति व्याख्यातारं। पश्यन्तु।
वृक्ष मृग तृण धान्य व्यंजन द्वंद्वेषु प्लक्षन्यग्रोधम नाम नाम तत्र सूत्रे अप्राणिवाचकान् शब्दान् परिगणयति वृक्ष मृग तृण धान्य व्यंजन इत्यादि तर्हि एतेषां जातिरप्राणिनाम् इत्यनेन नित्यतया प्राप्तम् तन्नित्यत्वं न भजेत विकल्पेन स्यात् इति एतदर्थम् एतेन वृक्षोऽपि परिगणितः स तु विषयः चिन्त्यः अत्र शास्त्रोक्तः विषयः तु द्रष्टव्यः वृक्षस्य अप्राणत्वम् उक्तं वर्तते तत्तु न सङ्गच्छेत् खलु अतः एकवारम् अहमत्र शेखरं पश्यन्नस्मि तत्र स्पष्टता कर्तव्या द्वन्द्वे विभाषा वृक्षेति सूत्रे ये प्राणिनः तेषाम् परे तु विकल्पार्थमिति अनुषज्यते सेनाङ्गत्वान् नित्यत्वं प्राप्ते सेनाङ्गत्वान् नित्यं ततः पूर्वमस्ति जातिरिति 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 बहुप्रकृतिः बहुवचनान्तावयोगः इत्यर्थः अतः वनस्पतिशब्देन वृक्षग्रहणम् अस्तु सेनाशब्देन दन्तग्रहणम् इदं प्रकरणशेषभूतम् येषु एकवचन द्विवचनविषयं यच्छास्त्रं प्राप्तं तद् बहुवचनान्तावय समुदायस्यैव तेन अबहुप्रकृतिक इतरेतरयोगः एव एतेन सङ्ग्रामं हस्त्यश्वरथपदातिभिः इति येन विधिः इति सूत्रस्थभाष्यप्रयोगः पातितैः रथनाकाशति चौपन्नम् तदाह जातिरिति जातिरिति को उक्तवान् जातिरप्राणिनाम् इति एकपदभावः अस्तु सः विषयः तु भिन्नः सेनाङ्गत्वान् नित्यं नित्ये प्राप्ते एषः विचारः शेखरेण कृतः अस्तु तत्त्वबोधिनिकारः किमपि कथयति वा इति पश्यामः तत्त्वबोधिनिकारः पशुग्रहणम् भाषामृग इति सूत्रे ये अप्राणिनः तेषां ग्रहणं जातिरप्राणिनाम् इत्येतदर्थम् जातिरप्राणिनाम् जातिप्राधान्ये अस्तु अस्तु नैव तत्त्वबोधिनिकारेणपि इदं नोक्तम् अतः काशिकायां का दृष्टिः इति एकवारं तत्र द्रष्टव्यम् नाम मम सञ्चयः कुतः चेत् भवन्तः अवगतवन्तः स्युः विभाषा वृक्षमृगतृणधान्य इत्यत्र वृक्षान् अपि अप्राणवाचकत्वेन गृहीतवान् एषः कः व्याख्याता मूले तु नोक्तम् भाषा वृक्षमृग इति सूत्रे ये अप्राणिनः तेषां ग्रहणं जातिरप्राणिनाम् इति नित्ये प्राप्ते विकल्पार्थम् इति अतः वृक्षस्य अप्राणत्वं तो न युज्यते इति भाति एवं खलु अस्तु एकवारम् अहं किञ्चिदेव समासेन काशिकायामपि दृष्टिपातं करोमि द्वितीयाध्यायः अस्ति चतुर्थः पादः अस्ति 12 च सूत्रं वर्तते समीचीनम् तत्र एकवारं पश्यामि 2 3 4 2 4 12 विप्रतिरुद्धं जानधिकरणवाची ततः विपूर्वं बहुप्रकृति फलसेना वनस्पति मृगशकुनि क्षुद्रजन्तुधान्यतृणानाम् इत्युक्तं महाभाष्यस्य इदं वचनं भवति वार्तिकत्वेन पठितम् येषां बहुप्रकृतिरेव द्वन्द्वे एकवद् भवति न द्विप्रकृतिः वदरामलके रथिकाश्वरोपलक्षणग्रोधौ अस्तु रुरुपृषतौ हंसचक्रवाकौ यूकालिक्षे व्रीह्यवौ कुशकाशौ नास्ति काशिकायामपि अयं विचारः नास्ति तत्र पदमञ्जर्यां वा अथवा न्यासे वा अयं विचारः
अपि न दृश्यते। भवतु नाम अत्र विदुषां किम् अभिमतम् इति एकवारम् अन्यानपि प्रक्ष्यामः। शेखरादिषु अन्यत्र तु इदं न दृश्यते, परन्तु बालमनोरमाकारः तु वृक्षाणामपि अत्र अप्राणत्वं स्वीकुर्वन् वर्तते। भवतु पश्यामः एकवारं। सद्यः एतस्य मतानुसारमेव समन्वयनं कुर्मः, अग्रे द्रक्ष्यामः। किं कथयति पश्यन्तु। नाम सूत्रचारितार्थे अप्राणिवाचकानां ग्रहणे तत्र विशेष प्रयोजनं यद् उक्तवान्, ये अप्राणिनः सन्ति तेषां ग्रहणं जातिरप्राणिनाम् इति नित्ये प्राप्ते विकल्पार्थम् इति कथयन्नस्ति एषः। तत्र किं कथयति चेत् व्याख्यातारं पुनः पश्यन्तु। वृक्ष मृग तृणधान्य व्यञ्जन द्वन्द्वेषु प्लक्षन्यग्रोधं पश्यन्तु। उदाहरणमपि दत्तवान्। प्लक्षः न्यग्रोधश्च, प्लक्षाः न्यग्रोधाश्च इति अप्राणिवाचकत्वेन स्वीकृतवान्। अग्रे मृगवाचकस्य उदाहरणं दत्तवान् रुरुपृषतम्, तृणवाचकस्य उदाहरणं दत्तवान् कुशकाशम् अस्तु, धान्यवाचकस्य उदाहरणं दत्तवान् व्रीहियवम् अस्तु। तत्र पुनः भ्रान्तः पश्यन्तु। अरे मृगशब्दम् अपि एषः अप्राणिवाचकत्वेन परिगणयन्नस्ति। अतः अत्रापि अस्य भ्रमः सञ्जातः। रुरुपृष कथं भोः, मृगे तु प्राणाः भवन्ति एव खलु। रुरवः ये सन्ति पृषताश्च ये वर्तन्ते तेषु तु प्राणाः वर्तन्ते एव। अतः एतद्द्वयस्य यद् ग्रहणं कृतं वर्तते तन्न युज्यते। इदानीम् एषः भ्रान्तः इति स्पष्टतया ज्ञायते खलु। अवगम्यते किल। कुशकाशम् इति अङ्गीकुर्मः। कुतः? तृणवाचकत्वं वर्तते। तृणेषु प्राणाः न भवन्ति, तत्रापि शुष्कतृणेषु न भवन्ति इति वक्तव्यम्। सस्यरूपाणि यानि तृणानि वर्तन्ते, परन्तु सस्यरूपस्य तु तृणत्वम् इति व्यवहारः न भवति। कर्तनं यस्य जातं पृथक् अस्माकं हस्ते वर्तते तस्यैव तृणमिति व्यवहारः भवति। कुशकाशम् इत्यपि अङ्गीकुर्मः। कुशानामपि तत्र तृणत्वं भवति। सत्यं न, कुशकाशम् इत्यस्यैव तृणत्वं। धान्यस्य अपि यथा व्रीहियवम्, तत्र तस्मिन्नपि प्राणाः न भवन्ति। एवमेव दधिघृतं व्यञ्जनरूपं वर्तते, तत्रापि प्राणाः न भवन्ति। एवं खलु। कथयति इत्येतेषु जातिरप्राणिनाम् इति नित्यविहित एकत्व अनित्यत्व। किं कथयति? नाम एतेषु ये परिगणिताः पूर्वं, तत्र भवन्तः वृक्षाणाम् उदाहरणं मा स्वीकुर्वन्तु, प्लक्षनग्रोधम् इति। अपि च मृगाणामपि उदाहरणं मा स्वीकुर्वन्तु, रुरुपृषतम्, अन्यथा भ्रमः भविष्यति। तद्विषयद्वयं त्यक्त्वा पङ्क्तेः समन्वयनं कुर्वन्तु। कुशकाशं, व्रीहियवं, दधिघृतम् इत्येतेषु जातिरप्राणिनाम् इति नित्यविहित एकत्व अनित्यत्वार्थम् अप्राणिवृक्षादिग्रहणमित्यर्थः। अवगम्यते खलु। अस्याः पङ्क्तेः अभिप्रायः नित्यविहित एकत्वं किं? जातिरप्राणिनाम् इत्यनेन नित्यतया खलु विधीयते। तस्य अनित्यत्वार्थम् अप्राणिवृक्षादिग्रहणम् इत्यर्थः। नाम अप्राणिवाचकाः ये सन्ति वृक्षादयः तेषां ग्रहणं। पुनः अत्र आगत्य वृक्षाणाम् अपि एषः ग्रहणं कुर्वन् अस्ति इति। अतः अत्रापि अग्रेपि पङ्क्तौ किं वक्तव्यमेतेन? अप्राणितृणादिग्रहणम् इति वक्तव्यं वस्तुतः। वृक्षशब्दः कथं भोः अप्राणिवाचकः? पुनः तत्र मृगशब्दस्यापि यद् ग्रहणं कृतं तेनापि एषः भ्रान्तः। मृगेषु प्राणाः न भवन्ति इति यदि केनापि उच्यते तत् सूत्रां सर्वथा न अङ्गीकर्तुं शक्यते। कथञ्चित् वा शास्त्रस्य प्रामाण्यं सः दर्शयति नाम। भवतु
तर्हि एतां पङ्क्तिं परिष्कृत्य एव अपेक्षितार्थं भवन्तः गृह्णीयुः श्रोतारः इति मम प्रार्थना। सन्ति एतादृशाः परिष्काराः अथवा दोषाः व्याख्यागताः बहवः सन्ति, तत्र अस्माभिः स्वयमेव बुद्ध्या परिवर्तनीयम्। एतादृशाः मध्ये मध्ये दोषाः भवन्ति चेदपि वयं कियता प्रामाण्येन पठन्तः स्मः इत्यपि विषयः स्पष्टतां याति। भवतु नाम। अग्रे किं कथयति चेत् अस्तु, तर्हि एतावता अस्माभिः एतेन मूले विद्यमानया पङ्क्त्या इदं ज्ञातम्। कया पङ्क्त्या? वृक्ष विभाषा वृक्ष इति सूत्रे ये अप्राणिनः तेषां ग्रहणं जातिरप्राणिनाम् इति नित्यप्राप्ते विकल्पार्थम् अस्ति। अतः सूत्रस्य वैयर्थ्यम् आवगच्छ त्वं पूर्वपक्षिन् इत्युच्यमानं वर्तते। पूर्वपक्षिणा सूत्रवैयर्थ्यं खलु प्रतिपादितं, तस्य कृते प्रयोजनं सूत्रप्रयोजनं कथ्यमानं वर्तते। अग्रे कथयति पशुग्रहणम् इदानीं प्राणिवाचकानां विषये उच्यमानं वर्तते। नाम पशुग्रहणं कुतः? परन्तु अग्रिमस्य विचारस्य तत्र स्पष्टतायै पुनः अग्रिमः पूर्वपक्षः अवगन्तव्यः। पूर्वपक्षः समाधानम्। एतावता अस्माभिः पूर्वपक्षेन आक्षिप्तस्य विषयस्य कश्चन निरासः कृतः। नाम अप्राणिवाचकानां तत्र नित्यतया प्राप्तिः जायमाना आसीत्, परन्तु विकल्पः अपेक्षितः। अतः सूत्रे केचन त्रिणादयः अप्राणिवाचकाः पठिताः शब्दाः। अग्रे कथयति नन्वेवमपि पशुग्रहणं व्यर्थम्। क्व? विभाषा वृक्ष मृगतृणधान्य व्यञ्जन पशु इत्युक्तं खलु। कुतः व्यर्थम् चेत् कथयति अग्रे तदुदाहरणे गोमहिषम् इत्यत्र जातिरप्राणिनाम् इति नित्य एकत्व नियमस्य अप्राप्त्या तन्निवृत्त्यर्थत्वायोगात् इत्यदाह। अग्रे समाधानं वक्ष्यते, परन्तु पूर्वपक्षम् अवगच्छन्तु। पशुग्रहणं व्यर्थम् कुतः इत्येतत् तत्र जातिरप्राणिनाम् इत्यनेन नित्यतया एकवद्भावस्य प्राप्तिरेव नास्ति। नित्यतया किम्? एकवद्भावस्य कथञ्चिदपि प्राप्तिः नास्ति। कुतः? पशवः प्राणिरूपाः भवन्ति खलु, न वा? अतः येषु प्राणिरूपेषु पशुषु तत्र नित्यतया एकवद्भावः एव न प्राप्यमाणः वर्तते। तर्हि विकल्पार्थं कुतः विभाषा वृक्ष इत्यादि सूत्रे पशु शब्दस्य ग्रहणं कर्तव्यं? व्यर्थं खलु। इत्येतत् एतादृशशङ्कायां जातायां परिहरति। किम् आह मूले पश्यन्तु। पशुग्रहणं हस्त्यश्वादिषु सेनाङ्गत्वान्नित्ये प्राप्ते इति तत्र पुस्तके मूले भवन्तः कॉमा स्थापयितुं शक्नुवन्ति। एतावत्याः एव पङ्क्तेः आदौ समन्वयनं कर्तव्यम्। पशुग्रहणं कुतः कथयति? हस्त्यश्वादिषु, हस्ति कश्चन पशुः वर्तते, अश्वः अपि कश्चन पशुः वर्तते। अङ्गीकुर्मः जातिरप्राणिनाम् इत्यनेन तत्र एकवद्भावः न प्राप्नोति नित्यतया, परन्तु यदा हस्त्यश्वादयः सेनाङ्गत्वं भजन्ते, हस्त्यश्वादयः पशवः केचन यदा सेनाङ्गत्वं भजन्ते, सेनायां तेषाम् उपयोगः स्वीक्रियते, सेनायाः अङ्गभूताः ते भवन्ति, तदा द्वन्द्वश्च प्राणिदूरसेनाङ्गानाम् इत्यनेन नित्यतया प्राप्यते एव खलु एकवद्भावः, वा न वा इत्युच्यते। तर्हि तत्र विकल्पार्थम् इति अनुषज्यते। नाम अत्र विकल्पार्थम् इति योजनीयम् उपरि मूले पङ्क्तौ योजयित्वा तत्र अर्थः अवगन्तव्यः। नाम विकल्पार्थमिति अनुषज्यते नाम इति तत्र मूले पशुग्रहणं हस्त्यश्वादिषु सेनाङ्गत्वान्नित्ये प्राप्ते
विकल्पार्थम इति यत् पूर्वम् उक्तं तद् अत्रापि अनुषज्यते तस्य अत्रापि प्रयोगं कृत्वा वाक्यस्य पूर्तिः कर्तव्या इत्यर्थः। पूर्वं किमुक्तं गतवाक्यं पश्यन्तु, नित्ये प्राप्ते विकल्पार्थं तद् विकल्पार्थम् अत्रापि प्रयोक्तव्यम् इति। अतः अग्रिमा पङ्क्तिः कथं पठनीया, पशुग्रहणं हस्त्यश्वादिषु सेनाङ्गत्वान् नित्ये प्राप्ते विकल्पार्थम्। अतः द्वन्द्वश्च प्राणितुरसेनाङ्गानाम् इत्यनेन यदा एते हस्त्यश्वादयः सेनाङ्गत्वं भजन्ते तदा तु नित्यतया एव एकवद्भावः प्राप्यते खलु। अतः तत्र नित्यतया प्राप्ते विभाषा वृक्षमृगतृणदहने इत्यत्र पशुपाठसामर्थ्यात् विकल्पः भवति। अतः तत्र गोमहिषाः इत्यादिवत् तत्र हस्त्यश्वं हस्त्यश्वाः इति प्रयोगः तत्र भवति खलु। पूर्वं तु अस्माभिः रथिकाश्वारोहम् इति उदाहरणं पठितं वर्तते आसीत्। इदमपि उदाहरणं भवितुम् अर्हति। द्वन्द्वश्चतुर्यसेनाङ्गानाम् इत्यस्य अत्रापि प्राप्तिः नित्यतया प्रदर्शयितुं शक्यते, परन्तु प्राप्तौ एतेन विकल्पः कर्तव्यः, विकल्पः अपेक्षितः इति। एतदर्थं पशुशब्दस्य चारितार्थ्यम् अस्ति एव भोः क्व प्रकृतसूत्रे। अतः सूत्रं व्यर्थम् इति नावगन्तव्यम्। अस्तु, इतोपि सन्तुष्टः नास्ति पूर्वपक्षी। सः एकमेकमपि शब्दं सूक्ष्मतया पश्यन् अस्ति। अतः पुनः पूर्वपक्षः स्थाप्यते तेन। अस्तु, भवता तत्र अप्राणिवाचकानां चारितार्थ्यं पठितम् उक्तं सूत्रे विद्यमानानाम् अप्राणिवाचकानां चारितार्थ्यम् उक्तं, विकल्पः अपेक्षितः। पशुवाचकानामपि चारितार्थ्यम् उक्तं, नित्यतया प्राप्तिः आसीत् एकवद्भावस्य, परन्तु विकल्पः अपेक्षितः। सत्यं, परन्तु पुनः अग्रे कथयति, नन्वेवमपि मृगशकुनिग्रहणं व्यर्थम् खलु। कुतः? पश्यन्तु, अत्र यहाँ पर पकड़ा गया व्याख्याता। कथं मृगग्रहणम् अत्र पुनः करोति? एतेन ज्ञायते पूर्वम् अप्राणिषु मृगग्रहणं यद् कृतवान् तद् भ्रमेण एव, सः भ्रमः एव तस्य वृक्षं मृग इति। अतः सः दोषः निश्चयेन परिष्कर्तव्यः एव। अतः कथयति, अन्यथा अत्र मृगचर्चामेव न कुर्यात् पुनः। अस्तु, पश्यामः, पठामः। नन्वेवमपि मृगशकुनिग्रहणं व्यर्थम्। सूत्रे मृगग्रहणम् अपि च शकुनिग्रहणम् इति व्यर्थं खलु। कथयति, तदुदाहरणे रुरुपृषतम् इति मृगवाचकानां, शुकबकम् इति तत्र शकुनिवाचकानां कथयति, जातिरप्राणिनाम् इति एकत्वस्य अपि च सेनाङ्गनिबन्धनत्व एकत्वस्य च अप्राप्त्या। नाम जातिरप्राणिनाम् इत्यस्य अपि अप्राप्तिः वर्तते, सेनाङ्गनिबन्धनैकत्वस्य नाम द्वन्द्वश्च प्राणितुर्यसेनाङ्गानाम् इत्यस्यापि अप्राप्तिः वर्तते। नाम सेनाङ्गनिबन्धनं यद् एकत्वं वर्तते तदपि अत्र न प्राप्नोति इति। कुतः? यतः रुरवः पृषताश्च कदापि सेनायां न प्रयुज्यन्ते। अथवा पूर्वं जातिरप्राणिनाम् इत्यनेन सह सम्बन्धं संस्थाप्य पश्यन्तु। रुरवः पृषताश्च एते ये मृगाः वर्तन्ते ते अप्राणिनः कदापि न वर्तन्ते, तेषु प्राणाः भवन्ति। अतः जातिरप्राणिनाम् इत्यनेन तत्र अप्राप्तिः, एकवद्भावस्य नित्यतया अप्राप्तिः। एवमेव शुकाः बकाः एते अपि सर्वेपि प्राणवन्तः एव भवन्ति। अतः जातिरप्राणिनाम् इत्यनेन अपि न प्राप्नोति। पुनः कथयति, सेनाङ्गनिबन्धन एकत्वस्य च अप्राप्त्या। कदापि सेनायां रुरवः न प्रयुज्यन्ते, न च पृषताः उपयुज्यन्ते, यथा हस्तिनः अथवा तत्र अश्वाः उपयुज्यन्ते। अतः सेनाङ्गत्वमपि येषां न भवति। एवमेव शुकबकादीनां शकुनीनां
अथवा पक्षिणाम् अपि सेनायां कथञ्चिदपि प्रयोगः न भवति। अतः उभयथापि अप्राप्तिः वर्तते। अतः अप्राप्त्या तन्निवृत्त्यर्थत्वाभावेन चार्थे द्वन्द्वः इति इत्येव इतरेतरयोग समाहारद्वन्द्वाभ्याम् एकत्वविकल्पसिद्धेः। अतः चार्थे द्वन्द्वः इत्यनेनैव इतरेतरयोगविवक्षायाम् इतरेतरयोगः भवति, समाहारविवक्षायाम् समाहारः भविष्यति। अतः मृगशकुनिग्रहणं सूत्रे व्यर्थम्। अतः मृगशकुनि सूत्रे मृगशकुनिग्रहणं व्यर्थम् अस्ति इति आशंकायां जातायां ततः अग्रे कथयति। किं कथयति तत् पश्यन्तु। नाम मृगाणां मृगैः एव इत्यादि मृगशकुनिग्रहणम् इत्यन्तम्। नाम मूले मृगाणां मृगैरेव इति वचनादारभ्य मृगशकुनिग्रहणम् इति एतावत् पर्यन्तम् यद्विवेचनम् उक्तं तेन विवेचनेन तत्र मृगशकुनिग्रहणम् अपि सार्थकम् अस्ति। तद्विवेचनं तु अस्माभिः पठनीयम् अस्ति। कथं सार्थकत्वं भजते तत् पठनीयं वर्तते। परन्तु ततः पूर्वमहं तदेव व्याख्यातुः तं दोषं परिष्कर्तुम् इच्छामि। मृगग्रहणं यत् पूर्वं कृतवान् खलु एषः, यत्र मया दोषः उक्तः आसीत्, क्व विभाषेत्यादि विकल्पार्थम् इत्यन्तं, तत्र मृगग्रहणं तु सुतरान् दोषाय अस्ति इति तु स्पष्टं जातमेव। कुतः पुनः अत्र आगत्य तस्य स्वयमेव प्रतिपादितवान् जातिरप्राणिनाम् इत्यस्य अप्राप्तिः वर्तते। कुतः? यतः प्राणवत्वं मृगाणां वर्तते। तत् सामान्येन अपि ज्ञायते। अतः सः प्रमादः परिष्करणीयः। प्रमादवशात् तत्र मृगग्रहणं जातम्। वृक्षग्रहणसन्दर्भे अपि अहं चिन्तयामि सोऽपि एकः प्रमादः एव अस्ति। कुतः? वृक्षाः अपि प्राणवन्तः एव भवन्ति, तेषु अपि प्राणाः भवन्ति। कुतः? यतः तेषां वर्धनम् इत्यादिकं सर्वमपि जायते इति कृत्वा। अतः पूर्वपक्षे वृक्षमृग इत्यादि ग्रहणं यद् कृतं तत् त्यक्त्वा तं विचारं भवन्तः अवगच्छन्तु। प्रथमः पूर्वपक्षः यः उपस्थापितः एतेन तेन अभ्रमः भविष्यति। भवतु नाम इदानीम् अत्र आगच्छन्तु। तर्हि मृगग्रहणम् अपि च शकुनिग्रहणम् एतस्य चारितार्थ्यम् उच्यते। सत्यम् अस्तु, जातिरप्राणिनाम् इत्यस्य प्राप्तिः नास्ति, द्वन्द्वश्च प्राणितूर्यसेनाङ्गानाम् इत्यस्यापि प्राप्तिः अत्र नास्ति। परन्तु अतः चार्थे द्वन्द्वः इत्यनेनैव सिद्ध्यति इति भवान् यदि वदन्नस्ति सत्यम्, परन्तु अत्र मृगशब्दस्य अपि च शकुनिशब्दस्य ग्रहणं यत् कृतं वर्तते तत्र प्रयोजनम् अस्ति। तत्र कश्चन सिद्धान्तः विवक्षितः अस्ति सूत्रकारस्य, तद् एवमेव व्यर्थं नास्ति इत्येतत् कथयति। किम्? मृगाणां मृगैः एव सह उभयत्र इतरेतरयोगे समाहारे च चार्थे इति द्वन्द्वः। नाम मृगवाचकानां मृगैः एव सह उभयत्र, उभयत्र नाम इतरेतरयोगद्वन्द्वे समाहारे च चार्थे द्वन्द्वः इति द्वन्द्वः। आदौ मूलपङ्क्तिः न पठिता मया, ताम् आदौ पठित्वा गच्छामः। मूले किमुक्तम्? मृगाणां मृगैः एव शकुनीनां तैः एव, नाम शकुनीनां शकुनिभिः एव उभयत्र द्वन्द्वः, अन्यैस्तु सह इतरेतरयोगः एव इति नियमार्थं मृगशकुनिग्रहणम् इत्यस्ति। अतः अस्याः पङ्क्तेः इदानीम् अर्थः अवगन्तव्यः। पश्यन्तु व्याख्यानम्। भवद्भिः मूलं पठित्वापि अवगतः स्यात् अर्थः, तथापि व्याख्यानम् अनुसरन्तः इतोपि सूक्ष्मतया स्पष्टतया च अस्य अर्थम् अवगच्छामः। विभाषा वृक्ष इत्यादि सूत्रे मृगग्रहणं शकुनिग्रहणं च कुतः इति वयं तस्य उत्तरं यच्छन्तः स्मः। तस्य उत्तरपक्षत्वेन समाधानम् इदानीं क्रियमाणं वर्तते। मृगाणां मृगैः सह, नाम मृगवाचकानां मृगवाचकैः सह उभयत्र, उभयत्र नाम इतरेतरयोगद्वन्द्वः समाहारद्वन्द्वः च, तदेव कथयति अग्रे, इतरेतरयोगे समाहारे च चार्थे द्वन्द्वः इति द्वन्द्वः इत्यनेन द्वन्द्वः भवति। अस्तु, सत्यम्, अङ्गीकुर्मः। भवता यदुक्तं पूर्वपक्षिणा तद् अङ्गीकुर्मः, भवति, उत्तमम्। यथा रुरुपृषतं रुरुपृषतौ इत्यादि समाहारः यदा तदा रुरुपृषतं,
इतरेतरयोगः तदा तदा द्विवचने रुरुपृषतौ इति। तत्र बहुवचने तु केवलः समाहारः एव भवति इति फलसेना वनस्पति मृग शकुनि मृगशकुनि इत्यनयोः वार्तिके अपि ग्रहणं कृतं वर्तते। अथ तामपि व्यवस्थां बुद्धौ स्थापयन्तु। समीचीनम्। अतः तत्र एकत्वे द्वित्वे एव च नाम द्वन्द्वघटित पदेषु यदि एकत्वं वर्तते अथवा द्वित्वं वर्तते तदा एव इतरेतरयोगद्वन्द्वः। बहुत्वे तु समाहारः इत्यपि न विस्मर्तव्यम्। समीचीनम्। ततः अग्रे किं कथयति? रुरुपृषतं रुरुपृषतौ इत्यादि। तथा शकुनीनां शकुनिभिः एव उभयत्र इतरेतरयोगे समाहारे च। उभयत्र नाम इतरेतरयोगे समाहारे च चार्थे द्वन्द्वः इत्यनेन द्वन्द्वः भवति। यथा शुकबकं शुकबकौ इति। समीचीनम्। कथयति मृगाणां तदितरैः शकुनीनां तदन्यैश्च। नाम मृगवाचकाः शब्दाः सन्ति, तेषां मृगवाचकानां शब्दानां तदितरैः नाम तद्भिन्नैः सह शकुनीनां तदन्यैः नाम शकुनिवाचकाः ये शब्दाः सन्ति तेषां तद्भिन्नैः कोऽर्थः नाम मृगाणां तदितरैः कोऽर्थः नाम मृगवाचकानां यदा मृगवाचकैः सह द्वन्द्वः न भवति, परन्तु मृगभिन्नवाचकैः यदा द्वन्द्वः कर्तव्यः तदा अपि च शकुनीनां तदन्यैः सह नाम शकुनिवाचकाः नाम पक्षिवाचकाः ये शब्दाः सन्ति तेषां पक्षिवाचकानां तद्भिन्नैः सह यदा इतरेतरयोगद्वन्द्वः कर्तव्यः तदा न समाहारद्वन्द्वः, तदा समाहारद्वन्द्वो न भवति इति। यथा रुरुशुकाः इति। रुरवश्च शुकाश्च। तत्र रुरुशुकम् इति न रुरुशुकाः इत्येव अथवा रुरुशुकौ इत्येव द्विवचने। एवं खलु? रुरुशुकौ अथवा रुरुशुकाः इत्येव प्रयोगः कर्तव्यः। तत्र समाहारः न। अग्रे कथयति अत्र पश्यन्तु रुरुः इति मृगवाचकः वर्तते, शकुनिवाचकः शुकः इति वर्तते। अतः कथयति एतादृशनियमार्थं मृगशकुनिग्रहणम् इत्यर्थः। अतः एतद्नियमकथनाय सूत्रकारेण तत्र मृगशकुनिग्रहणं कृतं वर्तते। अतः मृगशकुनिग्रहणमपि वैयर्थ्यं भजते इति यद्भवता उच्यते तथा नास्ति। अत्र काचित् विवक्षा वर्तते सूत्रकारस्य। अतः तस्य प्रयोजनम् आदाय प्रयोजनं पुरस्कृत्य एव अत्र अस्माभिः सूत्रस्य तत्र उपयोगित्वम् अवगन्तव्यम्। तस्य वैयर्थ्यं नास्ति इति। समीचीनम्। अस्तु। ततः अग्रे कथयति एतावतापि पूर्णतया आश्वस्तः नास्ति। कः? पूर्वपक्षी। स एकैकस्य शब्दस्य यावत् पर्यन्तं चारितार्थ्यं न ज्ञास्यति तावत् पर्यन्तं सः तूष्णीं न स्थास्यति। अतः इदानीम् अवशिष्टं यद् युगलत्रयं वर्तते सूत्रे किं पूर्वापर अश्ववडव पूर्वापर अधरोत्तर इति तद्विषये अपि एषः स्पष्टतां करिष्यति। तत्र युगलत्रयं वर्तते। अश्ववडव इति एकं, पूर्वापर इति द्वितीयम्, अधरोत्तर इति तृतीयम्। तत्र अश्ववडव इत्यस्य चारितार्थ्यस्य विषये पश्चात् वक्ष्यति। नाम तत्रापि आक्षिपति। तत्र पक्षात् आक्षेप्स्यति, पश्चात् आक्षेपं करिष्यति। परन्तु ततः पूर्वं उपान्तिमम् अन्तिमं च युगलमादाय तत्र शङ्कमानः अस्ति। तत्र पूर्वपक्षम् उपस्थापयन् अस्ति। पूर्वपक्षी किं कथयति तत् पश्यन्तु। ननु पूर्वापरग्रहणम् अधरोत्तरग्रहणं च व्यर्थम्। कुतः? चार्थे द्वन्द्वः इत्येव सिद्धेः। जातिरप्राणिनाम् इत्यादि नित्यैकत्वस्य तत्र अप्रवृत्त्या तन्निवृत्त्यर्थत्वासंभवात्। नाम जातिरप्राणिनाम् इत्यस्य तत्र प्राप्तिः नास्ति। नित्य एकत्वस्य तत्र अप्रवृत्त्या नाम प्रवृत्तिः नास्ति। कुतः प्रवृत्तिः नास्ति?
तत्र जातित्वं न स्यात्, अतः प्रवृत्तिः नास्ति। प्राणित्वम् अप्राणित्वं तु पूर्वापर इत्यनेन शब्देन नावगम्यते। यस्य विशेषणं भविष्यति तद् विशेष्य रूपं दृष्ट्वा तत्र तेषां तस्य जातित्वम् अस्ति वा अजातित्वम् अस्ति वा इति निर्णयः कर्तुं शक्यते। यतः यदा विशेष्यं पूर्वापर इति शब्दस्य विशेष्यं यदि पुल्लिङ्गस्थं वर्तते तर्हि कथं तस्य नाम कश्चन प्राणवाचकः यदि कोऽपि वर्तते, प्राणवान् यदि कोऽपि विशेष्यरूपः वर्तते, तर्हि पूर्वापर अधरोत्तर इत्यनयोः शब्दयोः प्राणिवाचकत्वं न भवति। अतः कृत्वापि जातिरप्राणिनाम् इत्यस्य प्रकृतिप्रवृत्तिः नास्ति। अतः किं कथितवान्? पूर्वापरग्रहणम् अधरोत्तरग्रहणं च व्यर्थं। कुतः? चार्थे द्वन्द्वः इत्येव सिद्धेः। यतः तेन समाहारोऽपि सिद्ध्यति, अपि च इतरेतरयोगोऽपि सिद्ध्यति खलु। कथयति जातिरप्राणिनाम् इत्यादि नित्य एकत्वस्य तत्र अप्रवृत्त्या तन्निवृत्त्यर्थत्व संभवात् तन्निवृत्त्यर्थत्व असंभवात्। नाम प्राप्तिरेव नास्ति तर्हि तस्य निवृत्तिः कुतः? असंभवः खलु। अत आह किमाह मूले पश्यन्तु। एवं पूर्वापरम् अधरोत्तरम् इत्यपि। एवं पूर्वापरम् अधरोत्तरम् इत्यपि। कुतः एवं नाम? एवं कथं नाम? पूर्वं यः सिद्धान्तः उक्तः, तत्र पशुशकुनि विषये यः सिद्धान्तः उक्तः तद्वद् अत्रापि। तत्र कः सिद्धान्तः उक्तः? मृगाणां मृगैरेव, शकुनीनां शकुनिभिः एव। यदि मृगाणां तदितरैः अथवा शकुनीनां तदन्यैः समासः भवति तर्हि इतरेतरयोगः एव, न तु समाहारः अपि। तादृशः एव नियमः अत्रापि प्रवर्तते इति। तदेव अग्रे कथयन्नस्य व्याख्याता। यथा मृगशकुनिग्रहणं मृगैरेव मृगाणां शकुनीनां तैरेव उभयत्र इति द्वन्द्वः, एवं पूर्वशब्दस्य अपरशब्देन एव तत्र एकवद्भावः समाहारे भवति। एवमेव अधरशब्दस्य उत्तरशब्देन एव उभयत्र इतरेतरयोगः समाहारे च द्वन्द्वः इति। सत्यम्, इतरेतरयोगोऽपि अपेक्षितः, समाहारोऽपि अपेक्षितः, विकल्पेन अपेक्षितः, परन्तु यथा तत्र सूत्रे युगलं पठितं किम्? पूर्वापर अधरोत्तर, तद्वदेव पूर्व इत्यस्य इतरेतरयोगः अथवा समाहारश्चेत् उभयं चेत् तर्हि पूर्वशब्दस्य उत्तरशब्देन यदा समासः क्रियते तदा एव द्वन्द्वः क्रियते, तदा एव तत्र विकल्पः। अपि च न पूर्वशब्दस्य अपरशब्देन यदा द्वन्द्वः क्रियते तदा एव एकवद्भावे विकल्पः। एवमेव अधरशब्दस्य उत्तरशब्देन सह यदा द्वन्द्वः क्रियते तदा एव एकवद्भावे विकल्पः। समीचीनं। यदि तु विपरीतमत्र कुर्मः, यथा पूर्वशब्दस्य अधरशब्देन सह समासं कुर्मः, अथवा अपरशब्दस्य उत्तरशब्देन सह समासं कुर्मः, अथवा पूर्वशब्दस्य उत्तरशब्देन समासं कुर्मः, परशब्दस्य अधरशब्देन समासं कुर्मः, अपरशब्दस्य अधरशब्देन समासं कुर्मः, एवं रीत्या यदि विपरीतं कुर्मः तदा तु इतरेतरयोगः एव। अतः कथयति अग्रे, अन्येन तु नाम यथा युगलत्वेन पाठः वर्तते तथा तत्र विद्यमाने तस्मिन् युगले यथा पूर्वोत्तर इत्यस्मिन् पूर्वापर इत्यस्मिन् अधरोत्तर इत्यस्मिंश्च यदि यस्य येन सह तत्र सन्निधिः वर्तते तदन्येन सह यदि समासं कुर्मः तदा तु केवलः इतरेतरयोगः एव। अतः कथयति अन्येन तु सह पूर्वोत्तरौ इत्यादौ इतरेतरयोगः एव। तर्हि पश्यन्तु, पूर्वोत्तरौ इति इत्यत्र पूर्व इति शब्दः वर्तते पूर्वापर इति युगलस्य, उत्तर इति शब्दः वर्तते अधरोत्तर इति युगलस्य। अतः उभयोः परस्परम् अन्यत्वं वर्तते। अतः अन्येन तु पूर्वोत्तरौ इत्यादौ इतरेतरयोगः एव इति नियमार्थं पूर्वापरग्रहणम् अधरोत्तरग्रहणं च इत्यर्थः। अतः तस्यापि चारितार्थ्यमस्ति भोः। एतत् पदद्वयस्यापि चार्थे द्वन्द्वः इत्यनेनैव तत्र सिद्धिर्भवति इति मत्वा भवता तत्र पूर्वापरोत्तर
तत्र पूर्वापर अपि च अधरोत्र इति शब्दद्वयस्य वैयर्थ्यं न प्रतिपादनीयम्। एवं खलु। अतः अनयोः अपि चारितार्थ्यविषये विचारितम्। ततः कथयति ननु अश्ववडवग्रहणं व्यर्थम् इति अग्रे कथयति। एकः एव अवशिष्टः खलु, एकं युग्मम् अवशिष्टम्, अन्यथा अस्माभिः सर्वस्यापि सूत्रस्य तावता चारितार्थ्यं प्रतिपादितं वर्तते। इदानीम् अश्ववडवग्रहणविषये चर्च्यते। किं कथयति? ननु अश्ववडवग्रहणं व्यर्थं कुतः कथयति अग्रे? सेनाङ्गत्वेऽपि पशुद्वन्द्वत्वादेव एकवद्भावविकल्पसिद्धेः इत्यत आह इति। अश्वः कश्चन पशुः, वडवा इत्यपि कश्चन पशुरेव। अतः सूत्रे तत्र पशुग्रहणं कृतमेव खलु। वृक्ष मृगतृणधान्य व्यञ्जन पशु इति पशुग्रहणं कृतमेव। अतः सूत्रे एव पशुग्रहणसामर्थ्यात् तत्र अश्ववडव इत्यनयोः ग्रहणं व्यर्थम्। यथा अश्वः पशुः वर्तते, वडवा इत्यपि पशुः एव वर्तते। अतः अश्ववडवग्रहणं प्रकृते न कर्तव्यम्। समीचीनम्। अतः इति वदति कः? पूर्वपक्षी वदन्नस्ति सेनाङ्गत्वेऽपि पशुद्वन्द्वत्वादेव एकवद्भावविकल्पसिद्धेः, नाम सूत्रे पशुग्रहणसामर्थ्यादेव अत्र एकवद्भावविकल्पस्य सिद्धिर्भवति। अतः अश्ववडवग्रहणं न कर्तव्यम् इति पूर्वपक्षिणा आक्षिप्ते सति तस्य समाधानमुच्यते। किमुच्यते? अश्ववडवयेति। मूले पश्यन्तु। अश्ववडवग्रहणं तु पक्षे नपुंसकत्वार्थम्। अन्यथा मूले किमुक्तम्? अन्यथा पूर्ववदश्ववडवौ इति स्यात् इति। किं स्वारस्यम् इत्येतत् क्रमेण पठन्तः गच्छामः तर्हि अत्रत्यं स्वारस्यमपि स्फुटं भविष्यति। किं कथयति? नपुंसकत्वविकल्पार्थम् इत्यर्थः। वार्तिके अश्ववडवग्रहणमिति नपुंसकत्वस्य विकल्पार्थं पठितं वर्तते। किं भोः, नपुंसकत्वस्य प्राप्त्यर्थं का बाधः तत्र इत्येतत् तत् अग्रिम पठिष्यमाण विवरणेन ज्ञास्यते। पुनः पूर्वपक्षम् उपस्थापयति। नपुंसकत्वविकल्पार्थम् इत्युच्यते खलु, तत्र पुनः आपत्तिं प्रकटयति पूर्वपक्षी। किं कथयति? ननु समाहारस्य एकत्वात् एव एकत्वसिद्धेः इदम् एकत्वप्रकरणम् समाहारे एव द्वन्द्वः इति नियमार्थमित्युक्तम् पूर्वं। क्व? द्वन्द्वस्य प्राणितूलसेनाङ्गानाम् इत्यत्र। तथा च पशुद्वन्द्वत्वात् एकत्वविकल्पे सति समाहारे वा इतरेतरयोगे वा द्वन्द्वः इति अनियमः पर्यवस्यति खलु। पशुद्वन्द्वात् नाम पशुद्वन्द्वः यः कृतः वर्तते, सूत्रे पशुग्रहणं यद् कृतं वर्तते खलु, तर्हि एकत्वविकल्पे सति समाहारे वा इतरेतरयोगे वा नाम तद् एकत्वं समाहारे वा कर्तव्यं वा इतरेतरयोगे कर्तव्यं वा इति अनियमः पर्यवस्यति। केन? पशुग्रहणसामर्थ्येन सूत्रे। यतः नियमः तु कः कृतः वर्तते? नियमः कृतः वर्तते एकत्वग्रहणं नाम एकत्वप्रकरणमिदं सर्वमपि समाहारे एव द्वन्द्वः यथा स्यात्। सत्यं, समाहार एव द्वन्द्वः यथा स्यात्। समाहारे इति न, तत्र समाहारः एव द्वन्द्वः यथा स्यात् इति नियमार्थमित्युक्तम्। तथा च पशुद्वन्द्वत्वात् नाम प्रकृते पशुग्रहणं यद् कृतं वर्तते एकत्वविकल्पे सति, एकत्वस्य विकल्पं खलु क्रियमाणं वर्तते केन? पशुग्रहणसामर्थ्यात्। गोमहिषं गोमहिषौ गोमहिषः इत्यादिषु यथा एकत्वविकल्पे सति समाहारे वा इतरेतरयोगे वा इति अनियमः पर्यवस्यति। नाम तद् एकत्वं समाहारे कर्तव्यः वा अथवा इतरेतरयोगे कर्तव्यः वा इति अनियमस्य प्रसक्तिः जायते, पर्यवस्यति इति।
ततः कथयति एवञ्च समाहारद्वन्द्वपक्षे सनपुंसकम् इति नपुंसकत्वम् इतरेतरयोगे तु नेति नाम इतरेतरयोगपक्षे तु न किं नपुंसकत्वं न इति नपुंसकत्वविकल्पस्य सिद्धत्वात् अश्ववडवग्रहणं व्यर्थमेव इत्यतः आह इति। नाम भवता पूर्वं किमुक्तं स्वारस्यं तत्र अस्ति पश्यन्तु। अश्ववडवग्रहणं पक्षे नपुंसकत्वार्थम् इति खलु उच्यते। पक्षे नपुंसकत्वं भवतः कृते अपेक्षते खलु। तत्तु पशुग्रहणसामर्थ्यात् विकल्पः लप्स्यते। नाम एकत्र एकत्वं भविष्यति, अपरत्र एकत्वं न भविष्यति। एकत्वे तत्र समाहारः एव, यत्र एकत्वं नास्ति, एकवद्भावः नास्ति, तत्र इतरेतरयोगद्वन्द्वः भवति इति पशुग्रहणसामर्थ्यात् जायते। गतपङ्क्तिद्वये इदमेव उक्तं वर्तते, एवं खलु। नाम समाहारः एव द्वन्द्वः यथा स्यात् इति नियमार्थम् इति उक्तम्, इति नियमः पूर्वमुक्तम्। परन्तु पशुग्रहणसामर्थ्यात् किं भवति, एकत्वविकल्पे सति समाहारे वा इतरेतरयोगे वा द्वन्द्वः इति सः पूर्वं नियमः यः उक्तः, सः नियमः अत्र अनियमत्वेन पर्यवस्यति। कुतः, विकल्पारम्भः कृतः, अतः। ततः एकस्मिन् पक्षे समाहारद्वन्द्वः लब्धः एव, अपरत्र इतरेतरयोगः लब्धः एव, अतः तत्र कथयन् अस्ति किम्, एवञ्च समाहारद्वन्द्वपक्षे सनपुंसकमिति नपुंसकत्वम् इतरेतरयोगपक्षे तु न इति नपुंसकत्वस्य विकल्पस्य सिद्धत्वात् पुनः अश्ववडवग्रहणं तत्र पक्षे नपुंसकत्वार्थम् अस्ति इति यद् भवता अत्र प्रतिपाद्यमानम् अस्ति तत्तु न युज्यते इति पुनः पूर्वपक्षम् उपस्थापितवान् पूर्वपक्षी। भवता तत्र नपुंसकत्वार्थम् इति उच्यते अश्ववडवग्रहणं कर्तव्यम् इति, अश्ववडवम् इति प्रयोगः लभ्येत इति एतदर्थम्। पूर्वम् अस्माभिः एतस्य उदाहरणेषु अश्ववडवम् अश्ववडवौ इति उदाहरणद्वयं दृष्टमेव। अतः पक्षे नपुंसकत्वम् अपेक्षितम् इति इत्येतदर्थम् अश्ववडवग्रहणं कर्तव्यम् इति यद्भवता उच्यते तत्तु पशुग्रहणसामर्थ्यात् समाहारस्य इतरेतरयोगद्वन्द्वस्य च विकल्पेन एव खलु सिद्ध्यति सनपुंसकम् इत्यनेन सूत्रेण, न वा? अतः किमर्थम् अश्ववडवग्रहणम् इति चेत् तस्य समाधानार्थं कथयति अग्रे किम्, अन्यथा परत्वात् पूर्ववदश्ववडवौ इति स्यात्। पश्यन्तु, अष्टाध्याय्याः क्रमं यदि भवन्तः पश्यन्ति तर्हि तत्र परत्वं भजते किम्, पूर्ववदश्ववडवौ तत्र कथयति, अग्रे कथयति, स्पष्टी भविष्यति। इह नपुंसकत्वविध्यभावे समाहारद्वन्द्वपक्षे अपि सनपुंसकम् इति नपुंसकत्वं बाधित्वा परत्वात् पूर्ववदश्ववडवौ इति पुंस्त्वं स्यात्। सनपुंसकमिति पूर्वशास्त्रम्, पूर्ववदश्ववडवौ इति परशास्त्रम्। अतः परत्वात् समाहारद्वन्द्वपक्षे अपि पुंस्त्वस्य एव प्राप्तिः स्यात् परत्वात्। अतएव पूर्ववदश्ववडवौ इत्यनेन अस्माभिः अश्ववडवौ इत्यादयः प्रयोगाः पठिताः। तत्र अन्यपि विशेषाः आसन्, ते अन्यविशेषाः तु अत्र सम्बद्धाः सद्यः न सन्ति। ते अन्यविशेषाः अस्माभिः विस्तरेण पूर्वं पठिताः वर्तन्ते। भवतु, परन्तु प्रकृते पक्षे यत् समाहारत्वात् त्वया सनपुंसकत्वम् इति उच्यमानं वर्तते, तस्य तत्र अपवादः तिष्ठति भोः। सः अपवादः वर्तते पूर्ववदश्ववडवौ इति। तर्हि पूर्ववदश्ववडवौ इति अपवादस्य उपस्थित्या समाहारे अपि तत्र नपुंसकत्वश्रवणं न भविष्यति। समाहारे अपि अश्ववडवः इति श्रवणं भविष्यति, यस्तु अनिष्टः अनपेक्षितः। अतः इत्येतद् बाधित्वा नपुंसकत्वं भवत्येव इति। अतः तस्यापि बाधः भवतु। पूर्ववदश्ववडौ इत्यनेन पूर्ववत् नाम अश्वशब्दस्य अश्ववडव इत्यनयोः मध्ये पूर्वपदं यद् वर्तते अश्व, तद्वत् लिङ्गं स्यात् समग्रस्यापि पदस्य। अतः तत्र समाहारे अपि
अश्ववडवः इति पुल्लिङ्गस्थः प्रयोगः यथा न स्यात् नाम पूर्ववदश्ववडौ इत्येतस्य नियमम् इत्येतस्य परत्वात् प्राप्यमाणस्य शास्त्रस्यापि बाधार्थम् अपि च शास्त्रस्यापि अप्रवृत्त्यर्थं सनपुंसकमित्यनेन तत्र नपुंसकत्वस्य एव विधानार्थम् अत्र अश्ववडवग्रहणम् अतीव विचिन्त्य सूत्रकारेण कृतं वर्तते इत्यर्थः। समीचीनम्। तत्र कथयति अधिकारप्राप्त पूर्ववदश्व इत्येतत्तु इतरेतरयोगद्वन्द्वे सावकाशमिति भावः। तर्हि तस्य प्रयोजनमेव नास्ति इत्यपि न वक्तव्यं त्वया। पुनः अग्रिमं पूर्वपक्षं पुनः न पूर्वपक्षी उत्थापयति इति चेत् पूर्वमेव तस्य शान्तिः क्रियमाणा वर्तते व्याख्यात्र किं अधिकारप्राप्त पूर्ववदश्ववडवौ इत्येतत्तु नाम इति एतत् सूत्रं तु इतरेतरयोगद्वन्द्वे सावकाशमिति तस्य वैयर्थ्यमपि भवान् मा अवगच्छतु। तस्य स्वकीयस्थाने वैयर्थ्यं सार्थक्यं वर्तते एव, चारितार्थ्यं वर्तते एव, परन्तु प्रकृते तस्य प्रवृत्तिः नापेक्षिता समाहारद्वन्द्वे तु तत्र नपुंसकत्वम् एव अपेक्षितम् इति एतदर्थं तत्र अश्ववडवग्रहणं सूत्रे क्रियते इति एतावान् विशेषः विभाषा वृक्ष मृगतृणधान्यव्यञ्जन पशुशकुन्यश्ववडवपूर्वापराधरोत्तराणाम् इत्यस्मिन् सूत्रे अस्माभिः पठितः। एतं विशेषं बुद्धौ आदाय एव समग्रः अपि विचारः सूक्ष्मतया अस्माभिः कर्तुं शक्यते। व्याख्यागतः यः दोषः अद्यतनः मया उक्तः तत्र किञ्चित् बुद्धिं कुर्वन्तु, अन्यथा सर्वदापि तत्र भ्रमः भवति। अतः तद्भ्रमवारणाय तत्र बुद्ध्या अस्माभिः प्रवर्तनीयं भवति। अन्येपि उद्ग्रन्थाः तत्र भवन्ति द्रष्टव्याः। भवतु, वयम् अग्रिमं सूत्रम् इदानीम् आरभामहे। अग्रिमस्य सूत्रस्य आरम्भं कुर्मः। अग्रिमं सूत्रम् इत्थं भवति। विप्रतिषिद्धं चानधिकरणवाची इति। सूत्रस्य पदच्छेदः द्रष्टव्यः। विप्रतिषिद्धम् इति प्रथमाविभक्तेः एकवचनम् अस्ति। चा इति अव्ययपदं वर्तते। अनधिकरणवाची इति प्रथमान्तं पदं वर्तते। तत्र अधिकरणं वक्ति इति अधिकरणवाची। वक्ति नाम वदति, कथयति वा इति। न अधिकरणवाची अनधिकरणवाची। आदौ तत्र अधिकरणं वक्तीति अधिकरणवाची। तत्र अधिकरण इति उपपदे वच इति धातोः णिनि इति प्रत्ययः भवति। उपपदसमासः च अत्र भवति उपपदमतिङ् इत्यनेन। णिनि प्रत्ययविधानं तु अग्रे अस्माभिः पठिष्यते कृत्सु, कृत्प्रकरणेषु इति तत्पुरुषसमासः। ततः न अधिकरणवाची अनधिकरणवाची इति उपपदगर्भनय तत्पुरुषसमासः अथवा उपपदतत्पुरुषगर्भनय तत्पुरुषसमासः अस्मिन् पदे वर्तते इति अस्माभिः विषयः ज्ञातव्यः, स्पष्टीकर्तव्यः भवतु नाम। ततः पदानुवर्तनं पश्यामः। विभाषा वृक्षमृगतृणधान्य इत्यादिभिः इत्यस्मात् सूत्रात् विभाषा इत्यनुवर्तते। अपि च द्वन्द्वश्च प्राणितूर्यसेनाङ्गानाम् इत्यतः द्वन्द्वः इत्यनुवर्तते। द्विगुरेकवचनम् इत्यतः एकवचनम् इत्यनुवर्तते। समीचीनम्। ततः तत्र सूत्रार्थप्रपञ्चम् अस्माभिः प्रवेष्टव्यम्। तत् कथयति, व्याख्यातारमनुसरामः। तदेव कथयति विभाषा इत्यनुवर्तते। विप्रतिषेधयोः विरोधः सः अनवस्थानलक्षणः।
विप्रतिषिद्धम् इत्युक्तं खलु। तर्हि विप्रतिषिद्धं नाम विरोधः। तर्हि विप्रतिषेधयोः इति न उक्तवान्, विप्रतिषेधः इति। विप्रतिषेधः विरोधः नाम विप्रतिषेधः विरोधः भवति। कुतः? सः अनवस्थानलक्षणः। सः विरोधः सः अनवस्थानं भवति, अवस्थानं न भवति। एकत्र उभयोः अवस्थानं न भवति इति कृत्वा विरोधः तत्र उच्यते। अतः विप्रतिषेधो नाम विरोधः, विप्रतिषिद्धं नाम विरुद्धम् इति तत्र अवगन्तव्यम्। प्रतिषिद्ध इति पदेन विरुद्धम् इत्यर्थः अवगन्तव्यः। ततः अधिकरणम् इत्यस्य विषये उच्यते। अधिकरणं नाम द्रव्यम् इत्युच्यते। अद्रव्यवाचि विरुद्धार्थं च यत् अनेकं सुबन्तं तदवयवकः द्वन्द्वः विभाषा एकवद्भावः एकवत्वं प्राप्नोति। विभाषा एकवद्भावकः इत्यर्थः। अस्तु, इदं सूत्रम् आरब्धं सद्यः अस्य अस्माभिः पदच्छेदमात्रं दृष्टं वर्तते। विस्तरेण तु अग्रिमपाठे अस्य सूत्रस्य सर्वोऽपि विषयः अस्माभिः चर्चयिष्यते। अद्य तावत् एतावदेव वयं पठिष्यामः। अत्रैव पाठस्य उपसंहारं कुर्मः। अग्रिमपाठे अग्रिमस्य विषयस्य चर्चा भविष्यति। एषः 12 पाठः अस्माकं सम्पन्नः। 13 पाठः अग्रिमः भविष्यति। मङ्गलं। मुनित्रयं नमस्कृत्य लुप्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः।